अर्ज्यतां गुणोत्कर्षः। कश्चन राजा, तस्य ऐश्वर्यम् अपारम्। अनेकविधानि रत्नानि, मौक्तिकानि, वज्रवैडूर्यादीनि च तेन सङ्गृहीतानि आसन्। एतादृशी अपारा सम्पत्तिः जगति अन्यस्य कस्यापि सविधे नास्ति इति चिन्तनम् आसीत् तस्य। अतः अतिथिभ्यः तां सम्पत्तिं साभिमानं दर्शयति स्म सः। अपारमूल्यवती सा सम्पत्तिः भूमेः अन्तः निर्मिते विशिष्टे रक्षागृहे स्थाप्यते स्म। तस्य गृहस्य रक्षणाय एकं सैन्यदलमेव नियुक्तम् आसीत् राज्ञा। कदाचित् कश्चन सन्यासी राजप्रासादम् आगतवान्। राजा तं यथोचितं सत्कृत्य प्रसङ्गवशात् स्वस्य सम्पत्तेः विषयमपि अवदत्। तदा सन्यासी अवदत्, अमूल्या सम्पत्तिः अस्ति किं तव? तामहं द्रष्टुमिच्छामि इति। राजा सन्यासिनं सम्पत्तिगृहं प्रति अनयत्। सम्पत्तेः प्रदर्शनाय सः स्वहस्तेन एकं दीपं गृहीतवान् आसीत्। दीपप्रकाशे रत्नमौक्तिकादीनि विशेषतः प्रकाशन्ते स्म। राजा सर्वाणि अपि एकैकशः अदर्शयत्। सन्यासी अपि कुतूहलेन सर्वम् अपश्यत्। राजा तु एकैकमपि कदा कुतः प्राप्तम् इति, तस्य वैशिष्ट्यं किम् इति च विस्तरेण वर्णयनासीत्। तावता सन्यासी हठात् राज्ञः हस्ते स्थितं दीपं मुखवायुना निर्वापितवान्। तस्मात् तत्र सर्वत्र अन्धकारः प्रसृतः। सन्यासी राजानम् अपृच्छत्, इदानीं किमर्थं भवतः रत्नमौक्तिकादीनि न प्रकाशन्ते इति। दीपः निर्विण्णः, अतः तानि न दृश्यन्ते। मम भटाः इदानीम् अन्यं दीपम् आनयन्ति, तदा एतानि प्रकाशयिष्यन्ते इति अवदत् राजा। राजन्, दीपप्रकाशस्य अभावे तु रत्नमौक्तिकादीनां महामूल्यता अपि अकिञ्चित्करी। यथा दीपः सर्वप्रकाशकः, तथा भवति आत्मविकासः, गुणोत्कर्षः च। तस्य सम्पादनाय वर्धनाय च प्रयासः करणीयः। गुणोत्कर्षस्य अभावे न कापि सम्पत्तिः उपकाराय भवति। सम्पत्तिः अस्थिरा, अद्य या अस्ति सा अग्रे कदाचित् विनष्टा भवेत्, किन्तु गुणोत्कर्षः तु शाश्वतः। सर्वोपकारकं तम् अर्जयितुं विकासयितुं च विशेषप्रयासः भवतु इति अवदत् सन्यासी।